orders. अथ एकादशोऽध्यायः भस्म के प्रकार। श्री नारद उवाच त्रिविधित्वं कथं चास्य भस्मनां परिकीर्तितम् एतत् कथय मे देव महत्कौतूहलं मम। श्री नारायण उवाच त्रिविधित्वं प्रवक्ष्यामि देवर्षे भस्मना श्रेणो महापापक्षयकरं महाकीर्तिकरं परं गोमयं योनिसंबंधं तद्धनस्तेव गृह्यते ब्राह्मे मंत्रेस्तु संदग्धं तच्छान्ते कृते होच्यते सावधानस्तु गृह्याणान् नरो वे गोमयं तु यत् अन्तरिक्षे गृहीत्वा तत् षडङ्गेन दहे दता पौष्टिकं तत्समाख्यातं कामदं च तथा शृणु प्रासादेन दहेदेतत् कामदं भस्मकीर्तितम् प्रातरुत्थाय देवर्षे भस्मावृतपरा शुचे गवां गोष्ठेषु गत्वा तु नमस्कृत्यातु गोकुलं गवां वर्णानुरूपाणां गृणीयात् गोमयं शुभं ब्राह्मणस्य च गोश्वेता रक्ता गोक्षत्रियस्य च पीतवर्णात् वेशस्य कृष्णशूद्रस्य कथ्यते पूर्णमास्याम् अमावास्याम् अष्टम्यां वा विशुद्धिधि प्रासादेन तु मन्त्रेण गृहीत्वा गोमयं शुभं हृदयेन तु मन्त्रेण पिण्डे कृत्वा तु गोमयं रविरश्मिषु सन्तप्तं शुचो देशे मनोहरे तुषेण च उषे वापे प्रासादेन तु निक्षिपेत् अरण्यद्भवमग्निं वा श्रोतियागारजं तु वा तदग्नो विन्यसेतं च शिवबीजेन मन्त्रतः गृह्णीयादथ तत्राग्नि कुण्डाद्भस्म विचक्षणः नवपात्रं समादाय प्रासादेन तु निक्षिपेत् केतके पाटली तद्वत् क्षीरं चन्दनं तथा नानासुगन्धिद्रव्याणि काश्मीरा प्रभृतीनि च निक्षिपेतत्र पात्रे तु सद्यो मन्त्रेण शुद्धधि जलस्नानं पुरा कृत्वा भस्मस्नानमतः परं जलस्नानं त्वसक्तश्च भस्मस्नानं समाचरेत् प्रक्षाल्य पादौ हस्तौ च शिरश्चेशानमन्त्रतः समुद्धूल्य ततः पश्चात् दाननं तत्पुरुषेण तु अघोरेण तु हृदयं नाभिं वामेन तत्परम् सद्यो मन्त्रेण सर्वाङ्गं समुद्धूल्या विचक्षणः पूर्ववस्त्रं परित्यज्य शुद्धवस्त्रं परिग्रहेत् प्रक्षाल्य पादौ हस्तौ च पश्चादाचमनं चरेत् भस्मनोद्धूलनाभावे त्रिपुण्डं तु विधीयते मध्याह्नात् प्रागजले युक्तं परतो जलवर्जितम् तर्जन्यामिका मध्ये त्रिपुण्डं च समाचरेत् मूर्ध्नि चैव ललाटे च कर्णे कण्ठे तथैव च हृदये चैव बाहुश्च न्यासस्थानं हि चोच्यते पञ्चाङ्गुल्येन सेन्मूर्ध्नि प्रासादेन तु मन्त्रतः त्र्यङ्गुले विन्यसेद्भाले शिरो मन्त्रेण देशिकः सद्येन दक्षिणे कर्णे वामदेवेन वामतः अघोरेण तु कण्ठे च मध्याङ्गुल्या स्पृशेत् बुधा हृदयं हृदयेनैव त्रिभिरङ्गुलिभिः स्पृशेत् विन्यसे दक्षिणे बाहो शिखामन्त्रेण देशिकः वामबाहो न्यसेत् धीमान् कवचेन त्र्यङ्गुले मध्येन सन्पृशेन्नाभ्या मीसाना इति मन्त्रतः ब्रह्मविष्णुमहेशाना तिस्रो रेखा इति स्मृताः आद्यो ब्रह्मा ततो विष्णु तदूर्ध्वं तु महेश्वर एकाङ्गुलेन न्यस्तं यत् ईश्वर तत्र देवता शिरो मध्ये त्वयं ब्रह्म ईश्वरस्तु ललाटके
कर्णयोरश्विनो देवो गणेशस्तु गले तथा क्षत्रियश्च तथा वैश्या शूद्रश्चोद्वलनं त्यजेत् सर्वेषाम् अन्त्यजातीनां मन्त्रेण रहितं भवेत् अदीक्षितं मनुष्याणां मपि मन्त्रं विना भजेत्। ओम श्रीमद्देवे भागवते महापुराणे अष्टादश सहस्र्यां संहितायां एकादश स्कंधे त्रिविध भस्म महात्म्य वर्णनम नाम एकादशोऽध्यायः संपूर्णम्।